हा तर्हि अत्र पश्यतु तर्हि द्रोणशब्दाद् उभयत्रापि नित्यं नित्यं नित्य आदिवृद्धिः भवति तर्हि किं किं भवति तत्र द्रौणिकम् इति भवति पूर्वपदस्य तु विकल्पेन आदिवृद्धिः भवति तर्हि यत्र वृद्धिः भवति अर्धद्रौणिकम् इति रूपं भवति यत्र वृद्धिः नास्ति तत्र किं भवति अर्धद्रौणिकम् इति रूपं भवति एवं रूपद्वयं तत्र भवति इति अग्रिममस्ति नातः परस्य इति अग्रिमं सूत्रं बहुत बार आपको बोला कि मेरे को 7:30 के पहले आना नहीं 6:30 वर्गम् एतदर्थं स्थापयामि अन्य कापि बाधा न भवेत् तस्मिन् समये इति परन्तु मम कुलगुरुमहोदयः जानाति अहं 5:00 उत्तिष्ठामि इति सः 5:00 दूरवाणीं करोति अनन्तरम् इदानीं मम कार् यानं वाश् कर्तुं कोऽपि आगतः सद् प्रति दिनद्वये कदाचित् तस्मै अहं समयं दत्तवान् 7:30 पूर्वं न आगन्तव्यं तथा सः आगच्छति एवं ते बुद्धिमन्तः इति किं सूत्रम् अस्ति तेषाम् अस्तु न अतः परस्य इति अग्रिमं सूत्रं न अतः परस्य तर्हि तत्र एवम् अस्ति न अतः परस्य इति अतः इति तप्रकरणं ह्रस्व अकारः इति अर्थः न अतः परस्य अर्थात् तत्र एवमस्ति अर्धात् परस्य परिमाण अकारस्य वृद्धिः न परिमाण आकारस्य वृद्धिः न पूर्वपदस्य तु वा नितातो इति यदि तत्र उत्तरपदं परिमाणवाचकं परन्तु तस्य आरम्भवर्णः यदि दीर्घः भवति तत्र किं न भवति वृद्धि न भवति एतत् श्रुत्वा कदाचित् अस्माकम् आश्चर्यं भवेत् अरे वृद्धि स्वयं भवति वृद्धि तत्र दीर्घः भवति चेत् तत्र पुनः वृद्धि आवश्यकता एव नास्ति तर्हि वृद्धि निषेधः किमर्थम् अत्र क्रियते इति प्रश्नः भवति कारणं यदि आकारः दीर्घः भवति उत्तरपदस्य आदिमस्वरः अकारः ह्रस्वः यदि सः दीर्घः भवति चेत् तत्र वृद्धि करोतु न करोतु कः भेदः भवति सत्यं न यदा यदा ह्रस्वः अस्ति तर्हि वृद्धिः दृश्यते पुनः यदि दीर्घः स्वयमेव तत्र अस्ति तर्हि किं भवति किं न अतः परस्य इति उक्तं न अतः परस्य इति तत्र एवमस्ति तेन तत्र किमस्ति तत्र किं भवति इति तत्र तस्य लाभः कः किञ्चित् अस्ति अतः इत्यस्य लाभः अस्ति तदहं वदामि तस्य किञ्चित् लाभः अस्ति अन्यत्र तदा तत्र उदाहरणेषु दृश्यते अस्तु एनिवे अर्धात् परस्य परिमाणाकारस्य तत्र किमस्ति किमुक्तं पुनः एकवारं पश्यतु न अतः परस्य इति न अतः परस्य इति तत्र एवमस्ति ह्रस्व अकारः यत्र भवति न अतः परस्य सूत्रार्थः एवं भवति किं किं सूत्रार्थः कथं भवति अनुवर्ति किं किं भवति इति वयं पश्यामः अर्धाद् परिमाणस्य पूर्वस्य तु वा इति अनुवर्तते उत्तरपदस्य इति अनुवर्तते किति तद्धितेषु अचामातेः अचोनिडिति वृद्धि अङ्कस्य सूत्रं तत्रैव सन्दर्भ सप्तम अध्यायस्य सूत्रमस्ति सप्तम अध्यायस्य तृतीयपादस्य सूत्रमस्ति अर्धशब्दः अर्धशब्दात् परवर्ती परिमाणवाची शब्दः तत्र अकारः तत्र नित् णित् कित् प्रत्ययः परे अस्ति चेत् तस्य वृद्धिः न भवति पूर्वपदस्य तु विकल्पेन वृद्धिः भवति पूर्वपदस्य तु विकल्पेन वृद्धिः भवति तर्हि कथं भवति इति पश्यामः यदा अर्धप्रस्थिकम् आर्धप्रस्थिकम् इति रूपद्वयम् अर्धप्रस्थिकम् आर्धप्रस्थिकम् इति रूपद्वयम् तत्र कश्चन लाभः अस्ति तदहं वदामि इदानीम् अग्रे तत्र पश्यतु प्रस्थशब्दः परिमाणवाची अस्ति
तर्हि अर्धप्रस्थेन क्रीतम् इत्यर्थः। अर्धप्रस्थेन क्रीतम् इत्यर्थे अर्धप्रस्थशब्दात् किं भवति? ठञ् प्रत्ययः भवति। अर्धप्रस्थशब्दात् ठञ् प्रत्ययः भवति। तर्हि इदानीं प्र इति तत्र ह्रस्वः अकारः, अत्तः तप्रकरणम् अस्ति। तर्हि तप्रकरणं कृतमस्ति इति कृत्वा तत्र किं भवति? तत्र ह्रस्वाकारः अस्ति इति कृत्वा ततः किं न भवति? वृद्धिनिषेधः भवति पूर्वपद उत्तरपदस्य परिमाणाकारस्य परिमाणशब्दस्य। तर्हि प्र इत्यस्य वृद्धिः न भवति। पूर्वपदस्य तु वानितातो, पूर्वपदस्य तु विकल्पेन वृद्धिः भवति। तर्हि अर्धप्रस्थिकम् इत्यपि रूपं भवति, आर्धप्रस्थिकम् इत्यपि रूपं भवति। प्र इत्यस्मात् परस्य अकारस्य वृद्धिः तु न भवति, कारण पूर्वनियमानुसारं वस्तुतः तत्र नित्यवृद्धिः भवितुम् अर्हति स्म। पूर्वनियमानुसारं तथैव करणीयमस्ति खलु। पूर्वसूत्रं यदा वयं पठितवन्तः न अर्धद्रोणेन क्रीतं तत्र द्रौणिकम् इति आसीत्, अत्र तथा न भवति। अर्धप्रस्थिकम् आर्धप्रस्थिकम् इति एवं भवति। तस्य अकारस्य किं प्रयोजनम्? अतः इति ह्रस्व अकारस्य किं प्रयोजनम् इति चेत् तत्र ह्रस्व अकारस्य किं प्रयोजनं? तप्रकरणस्य प्रयोजने कामेडी अस्ति किञ्चित्, तदनन्तरं वदामि। कारणं तप्रकरणेन किं भवति? केवलं ह्रस्वाकारस्य एव भवति। तप्रकरणेन कोऽपि लाभः न दृश्यते प्रत्यक्षतया इति अस्ति। अकार क्रियते चेदपि तत्र किं भवति? तपरकरणं न करोति चेत् किं भवति? तपरकरणं न करोति चेत् अतः इति न करोति चेत् अकरोति चेत् किं भवति? अकारस्य न भवति। आकारस्य भवति न भवति इति भेदः नास्ति खलु तप्रकरणेन। ह्रस्व अकारस्य निषेधः करणीयः। तपरकरणं तदर्थमिति वदति चेत् ह्रस्व अकारस्य निषेधार्थं तपरकरणं कृतं चेत् दीर्घ आकारस्य अन्यथापि किं कः तथा भेदः एव नास्ति। तत्र आकारः एव अस्ति, तत्र वृद्धिः भवति न भवति, कः भेदः भवति? वृद्धिरेव भवति खलु इति अस्ति। तर्हि परन्तु तस्य लाभः अस्ति, प्रयोजनम् अस्ति, तदनन्तरं वदामि। तर्हि अतः किम् इति तत्र उक्तम् आर्धकौटुम्बिकम् इति रूपम् उक्तम्। आर्धकुटुम्बिकं तत्र कुडव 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 कौडविकं कौडविकम् अस्ति, कौडविकम् आर्धकौडविकं। कुडव इति परिमाणवाचकः शब्दः। कुडव कुडव इति परिमाणवाचकः शब्दः। अर्धेन कुडवेन तत्र अर्धेन कुटवेन इति कृतम् इत्यर्थे अर्धप्रस्थेन इति पूर्वमुक्तम् अर्धकुटवेन कृतम् इत्यर्थे तत्र कु अस्ति, तत्र अकारः नास्ति। कु इति उकारः अस्ति उत्तरपदस्य, आदि अच्छ उकारः अस्ति, अकारः नास्ति। तेन कारणेन तत्र किं भवति? तत्र आदिवृद्धिः भवति, नित्यं वृद्धिः भवति। तदेव अतः इति शब्दस्य प्रयोजनम्। अतः इति दलस्य प्रयोजनमस्ति। तत्र प्रत्युदाहरणम् आर्धकौडुविकम्, आर्धकौडविकम् इति। तत्र कु अस्ति, आ नास्ति। प्रस्थिकम् इत्यत्र प्र अकारः अस्ति, अत्र कु अस्ति। कु अस्ति इति कृत्वा अत्र अयं नियमः न प्रवर्तते, अत्र नित्यं वृद्धिः भवति। तेन आर्धकौडविकम् इत्यपि रूपं भवति, अर्धकौडविकम् इत्यपि रूपं भवति। कारणं तत्र अर्धशब्दात् विकल्पेन अस्ति खलु, तत्र अर्धकौडविकम् इत्यपि रूपं भवति, आर्धकौडविकम् इत्यपि रूपं भवति। तत्र एवमस्ति। तपरः किम् इति अस्ति। तपरः किम् इत्यस्य अर्धकार्यां भवा अर्धकारी, अर्धकारी भार्या इत्यत्र वृद्धिनिमित्तस्य इति पुंवद्भावनिषेधः न स्यात्। तत्र एवं नियमः। यदा तत्र एवमस्ति अर्धकारी, यदा अर्धकारी इत्युक्ते किमस्ति? एकः परिमाणवाचकः शब्दः। अर्धकारी भार्यः इत्युक्ते कः विवाहं कृतवान्
तस्मिन् समये पत्नी गृहाय सः किमपि अर्धकारी किमपि दत्तवान् अर्धकार्या भव इति अर्थे यदा पुरातनकालस्य एक खारी इति एक परिमाणवाचकः तस्य अर्धखारी तर्हि 2 क्विण्टल् वा तादृशं किमपि धान्यं किमपि पत्नी गृहाय यः दत्त्वा एकस्याः विवाहं कृत्वा आनीतवान् सा पत्नी अस्ति अर्धखारी भार्या तर्हि अर्धखारी भार्या यस्य अस्ति अर्धखारी सा च असौ भार्या यस्य अर्धखार्या भव इति अर्धखार्या भव इत्यर्थे अर्धखारी सा च असौ भार्या यस्य इति पुल्लिङ्गवाचकशब्दः तथा भवति अर्धखारी भार्या इति भवति तत्र एवं नियमः अस्ति भवन्तः जानन्ति वयं पूर्वं पठितवन्तः तद् एकं सूत्रं भवन्तः स्मरन्ति तत्र किं सूत्रमस्ति तद् वृद्धिनिमित्तस्य च तद्धितस्य आरक्तविकारे इति सूत्रमस्ति स्मरति वृद्धिनिमित्तस्य च तद्धितस्य आरक्तविकारे इति सूत्रेण तत्र किं भवति पुंवद्भाव निषेधः भवति वृद्धिनिमित्तस्य च तद्धितस्य आरक्तविकारे इति स्त्रियाः पुंवद्भाव इति सूत्रं वयं पठितवन्तः एतत् सर्वं सूत्रं कुत्र भवति समासाश्रय प्रकरणे एतानि सूत्राणि सन्ति समासाश्रय प्रकरणे एकनिमेषं पश्यतु समासाश्रय प्रकरणं पश्यतु तत्र एतत् सूत्रं प्राप्नोति वृद्धिनिमित्तस्य च अरक्तविकारे इति सूत्रम् सूत्रसंख्या वदति चेत् सरलं भवति अहमपि निष्कासयितुं शक्नोमि 840 बहुव्रीहि समासः वर्तते बहुव्रीहि समासः वर्तते 840 वा एकवारं भवन्तः द्रष्टुं शक्नुवन्ति चेत् वरम् तत्र एवं नियमः अस्ति 840 स्त्रियाः पुंवद्भाषितपुंस्कादनुं समानाधिकरणे स्त्रियाम् अपूरणि प्राव इति पुंवद्भावः भवति पुंवद्भावः भवति चेत् तत्र एवम् अस्ति नियमः तत्र कुत्रचित् पुंवद्भावनिषेधः अपि अस्ति अग्रे तस्य एकं सूत्रमस्ति एतत् किं सूत्रं 40 पुस्तके तु वृद्धिनिमित्तस्य च तद्धितस्य अरक्तविकारे इति वृद्धिशब्देन विहिता या वृद्धिः तद्हेतुः यः तद्धितः अरक्तविकारार्थः तदन्तः स्त्री न पुंवद् भवति अर्थात् पुंवद्भाव निषेधः भवति यदि वृद्धिनिमित्तः भवति चेत् वृद्धिशब्देन विहिता या वृद्धिः तद्हेतुः वृद्धिशब्देन विहिता या वृद्धिः तत् हेतुः अर्थात् वृद्धेः निमित्तं यद् भवति तादृशवर्णः अस्ति चेत् तत्र किं भवति तत्र पुंवद्भावनिषेधः भवति वृद्धिनिमित्तं भवति चेत् अत्र किं कृतम् इदानीम् आचार्यः उक्तवान् आकारः वृद्धिनिमित्त तत्र किम् उक्तं तत्र इदानीम् अस्माभिः किं करणीयं निषेधसिद्धि भवितव्यं भवति पुंवद्भावनिषेधः भवति तत्र पुंवद्भावः नापेक्षितः अत्र तत्र पुंवद्भावनिषेधः कदा भवति वृद्धिनिमित्तकं भवति चेत् भवति वृद्धिनिमित्तकं भवति चेत् भवति तर्हि आचार्यः किं कृतवान् अत्र न अतः इत्यनेन एकवारं पूर्वं पुनः स्त्रियाः पुंवद्भावात् वृद्धि स्त्रियाः पुंवद्भाषितपुंस्कात् अपूरणि प्रामा इति तत् सूत्रमस्ति तेन सूत्रेण तत्र किं भवितुमर्हति
तेन सूत्रेण पुंवद्भावः प्राप्तः। अत्र पुंवद्भावः प्राप्तः। तस्य पुंवद्भावस्य किं भवति? वृद्धिनिमित्तस्य च तद्धितस्य आरक्तविकारे इति निषेधः अस्ति। निषेधः भवति। निषेधसिद्धि प्राप्तुं तत्र किम् आवश्यकं? तप्रकरणम् आवश्यकं। तेन अत्र पुंवद्भावः न भवति, अर्धकारी भार्या इत्येव भवति। अन्यथा किं भवति? अर्धकारी भार्या इति तत्र ह्रस्वः भवति, तत्र पुंवद्भावः भवति। अत्र पुंवद्भावः अपेक्षितः नास्ति। अत्र अर्धकारी रूपं किं भवति? अर्धकारी इत्येव अस्ति, अर्धकारी भार्या इति अस्ति। अन्यथा किं भवति? पुंवद्भावः भूत्वा अर्धकारी भार्या इति भवति। तत्र एवमस्ति, तत्र पुंवद्भावनिषेधः भवति अत्र। तदर्थं तत्र वृद्धिनिमित्तस्य इति पुंवद्भावनिषेधनिमित्तं निषेधः पुंवद्भावनिषेधः न स्यात् इति अत्र। पुंवद्भावनिषेधः न स्यात् इत्यर्थः। तावदुक्त्वा शताचठन्यता वशते। अत्र सर्वसूत्राणि किञ्चित् एवमेवम् एतादृशसूत्राणि भवन्ति, अतिवेगेन गन्तुं वयं न शक्नुमः। एवं किञ्चित् विचित्रसूत्राणि भवन्ति। शतात् च ठन् यतौ अशते इति अग्रिमं सूत्रम्। एकं सूत्रमपि पश्यामः। एतत् सरलं सूत्रमस्ति। तत्र किमस्ति? सूत्रं पश्यामः। अर्हीयेषु अर्थेषु शतात् ठन् यतौ स्तः न तु शते अर्थे इत्यर्थः। अर्हीयेषु अर्थेषु शतात् ठन् यतौ स्तः न तु शते अर्थे इत्यर्थः। तत्र एवमस्ति। अर्हीयेषु कृतेन क्रीतम् इत्याद्यर्थेषु शतशब्दात् किं भवति? ठन् प्रत्ययः भवति अथवा यत् प्रत्ययः भवति। परन्तु शतशब्दस्य शतः अर्थः न स्यात्। शतमिति सौ इति अर्थः न स्यात्। तत्र अर्हीयेषु अर्थेषु इति क्रीत इत्यादिषु अर्थेषु शतशब्दात् ठन् प्रत्ययः स्यात्, यत् प्रत्ययः अपि अशते। अशते इति उक्तम्। अशते इत्युक्ते किं भवति? शत इति संख्या सौ अभिधेयः नास्ति चेत्, यदा यदा उदाहरणं पश्यतु। शतेन क्रीतं, शतेन क्रीतं, शतेन क्रीतम् इति किं भवति? शतिकम् अथवा शत्यम्, शतिकम् अथवा शत्यम् इति तत्र भवति। शतेन क्रीतम् इति तत्र पश्यतु। शतिकम् इत्युक्ते शतम् इति अर्थः तत्र नास्ति। शतम् इति अर्थः संख्यार्थः नास्ति तत्र। शतेन क्रीतम् इति वस्तुविशेषः शतिकम् अथवा शत्यम्। यत्र ठञ् प्रत्ययः भवति चेत् शतिकं भवति, यत् प्रत्ययः भवति चेत् शत्यं भवति इति तावत्पर्यन्तम् उक्त्वा तत्र अहम् इदानीं तिष्ठामि। एतस्य दलप्रयोजनम् यथा वयं श्वः चर्चां कुर्मः। समयः अभवत् इदानीं 7:30 शीघ्रं गन्तव्यमस्ति।